पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः शारदाम्बिकायाः आशीर्वादेन भवद्विधानां विदुषां सहायेन कृपाकटाक्षेण च व्यासश्री ज्ञानदीप परियोजनायाः इयं धारा प्रचलिता अस्ति। अस्यां धारायां भारतवर्षस्य लब्धप्रतिष्ठाः विद्वांसः आगत्य एव प्रायशः प्रसिद्धकाव्यनाट्यकानां चर्चां कुर्वन्ति। केन उपायेन तत्र गवेषणा भविष्यति तस्मिन् विषये अपि महती चर्चा तैः क्रियते। अद्य अस्माभिः सह संयुक्ताः सन्ति पुरी केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागीयाः आचार्याः युवानः संस्कृत क्षेत्रे सर्वत्रैव ज्योतिष्कायमाणाः आचार्याः सुशांत कुमार राज महोदयाः। इमे महोदयाः संस्कृत साहित्यस्य तलस्पर्शी विद्वांसः इति सर्वे जानन्ति। विशेषतया यूनां कथम् उन्नतिः स्यात् तदर्थमपि सदा सर्वदा चेष्टन्ते। परम सौभाग्यात् अद्य ते अस्माभिः सह संयुक्ताः सन्ति। व्यासश्री परिवार पक्षतः तेषां स्वागतं क्रियते। भवताम् एव वचनामृतं श्रोतुं भारतवर्षस्य सर्वेषु राज्येषु अत्र विद्वांसः उपस्थिताः सन्ति। यूट्यूब मध्ये अपि केचित् पश्यन्ति। अद्य भगवदाचार्य प्रणीत काव्येषु गवेषणाधारा इति विषयमुरीकृत्य राजमहोदयाः एव स्वकीयं वक्तव्यम् उपस्थापयिष्यन्ति। राजमहोदयास्तु साहित्यक्षेत्रे परिचिताः विद्वांसः, तेषां विशेषपरिचयस्य आवश्यकता नास्ति। अस्माकं ये अध्यक्षाः हरेकृष्ण सत्पथि महोदय इदानीम् अन्यत्र कार्ये व्यस्ताः सन्ति। ते 15 निमेषानन्तरमेव आगमिष्यन्ति। तेषाम् आगमनानन्तरमेव तेषां आशीर्वाद प्राप्तिर्भविष्यति। इदानीम् अहम् अनुरुन्धे अस्माभिः सह ये संयोजकाः सन्ति रायगंज विश्वविद्यालयस्य प्रसिद्धाः शाब्दिकाः काव्यशास्त्रे विद्वांसः प्रशांत कुमार महला महोदयाः वैदिक मंगलाचरणम् उपस्थापयितुं शृंगेरीतः समागताः सन्ति दुर्गाशरण रथ महोदयाः। अहम् अनुरुन्धे यत् प्रशांत कुमार महला महोदय इदानीं कार्यक्रमं परिचालयन्तु। अस्माकं विश्वनाथ महतो तत्र टेक्नीशियन् रूपेण अस्ति। पुनश्च पण्डा महोदय केन्द्रस्य शाखानिधि अत्र सन्नद्धाः सन्ति। अनुरुन्धे महोदय कार्यक्रमं परिचालयन्तु। जयतु भारतं जयतु संस्कृतम्। प्रशांत ये मंगलाचरण भाई ना मंगलाचरण हाँ दुर्गाचरण तो अच्छी दुर्गाचरण रथ महोदय एव मंगलाचरणं कुर्वन्तु। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः विहोत्रा दधे वयुना विदेक इन्महि देवस्य सवितुः परिष्टुतिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूलमस्य पाग्गुं सुरे स्वाहा
इरावती धेनुमतीः भूतग्सूयवसिनी मनो वेदशस्या व्यस्कभ्नारोदसी विष्ण एते दाधरथ पृथिवीमभितो मयूखैः स्वाहा विष्णोऽन्द्रकां वीर्याणि प्रवोचं यः पार्थिवानि विममे रजाघ्नुषि यो अस्कौभायदुत्तरग्ंसधस्थं विचक्रमाणस्त्रे धूरुवायो विष्णवेत्तवा हरिः ओम्। ॐ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमन्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषाम् आचार्याः गुरवः प्रातस्मरणीयाः बहूनां विश्वविद्यालयानां कुलपतिचराः छात्राणाम् उपकारार्थं दत्तप्राणाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः येषाम् अनुप्रेरणया येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं प्रातः नमस्याः गुरवः आचार्याः हरेकृष्ण सत्पथि महोदयाः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अपि च कार्यक्रमस्य प्रारम्भे तेषां स्वागतं व्याहरामि व्यासश्री परिवारपक्षतः। पुनश्च अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः तेषां परिचयस्य आवश्यकता नास्ति, भवन्तः सर्वे जानन्ति। ते अस्माकं कृते बहु परिचिताः आशु कवयः तलस्पर्शिनः विद्वांसः अपि च छात्राणां कृते दत्तप्राणाः। छात्राणां कथम् उन्नतिः भविष्यति, छात्राः कथम् उपकृताः भविष्यन्ति एतदर्थं ते सदैव जतमानाः भवन्ति। यत्र कुत्रापि तिष्ठन्तु नाम यथा अस्य कार्यक्रमस्य बाधः न स्यात्, निरविच्छिन्नतया अस्य अयं कार्यक्रमः प्रचलिष्यति तदर्थं ते कार्यं कुर्वन्ति। ते भवन्ति अस्माकं समन्वयकाः आशुकवयः अलङ्कारिकाः बुद्धेश्वर षडङ्गी महोदयाः। तेषामपि अत्र कार्यक्रमस्य प्रारम्भे व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञताम् अपि च अभिनन्दनं व्याहरामि। महदिदं सौभाग्यम् अद्य ये अस्माकम् आधारपुरुषरूपेण विराजन्ते ते अस्माकं समेषां परिचिताः छात्राणां छात्रसमाजे लब्धप्रतिष्ठिताः छात्राणां कृते दत्तप्राणाः छात्राणां कथम् उपकारः भविष्यति ते अपि सदैव जतमानाः सन्ति, चिन्त्यमानाः सन्ति। ते भवन्ति अस्माकं मम ज्येष्ठ भ्रातृकल्पाः आचार्याः सुशांत कुमार राज महोदयाः। तेषां परिचयस्य आवश्यकता नास्ति, यतोहि ते अस्माकं परिवारस्य सदस्याः एव। ते इदानीम् उत्कलप्रदेशे अवस्थितस्य पुर्याम् अवस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य सदाशिव परिसरस्य संस्कृत साहित्य विभागस्य विभागीय मुख्याः भवन्ति इति हेतोः एतदेव तेषां परिचयः। अपि च तेषां कृतिः विषये भवन्तः सर्वे जानन्ति। ते कवयः, साहित्यिकाः, अलङ्कारिकाः अपि च छात्राणां कृते दत्तप्राणाः। छात्राणां कथम् उपकारः भविष्यति सदैव कार्यं कुर्वन्ति अस्मिन् विषये इति हेतोः महदिदं सौभाग्यं, यतोहि अयं कार्यक्रमः छात्राणां कृते प्रचलति इति हेतोः ते अद्य यत्किमपि उपस्थापयिष्यन्ति तत् सर्वं छात्राणाम् उपकाराय एव भविष्यति। तेषाम् अद्य आलोच्य विषयः वर्तते श्रीमद् भगवद आचार्य प्रणीत काव्येषु गवेषणाधारा। अयं नूतनः विषयः, बहवः छात्रा मन्ये न जानन्ति अयं भगवता आचार्यः कः, तेषां का कृतिः वर्तते, तत्र कथं गवेषणाधारा भवितुम् अर्हति अस्मिन् विषये ते आलोचनं करिष्यन्ति। अतः व्यासश्री परिवार पक्षतः तेषां कार्यक्रमस्य प्रारम्भे स्वागतं व्याहरामि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्य कार्यक्रमस्य ये भवन्ति
वैदिक वा नन्दिवाक्यं जे उपस्थापयन्ति प्रति भानुवासरं ते भवन्ति अस्माकं समेषां परिचिताः स्नेहभाजः। तत्र आचार्यः दुर्गा शरणरथ महोदयः ते इदानीं शृङ्गेरी तत्र शृङ्गेरी विद्यापीठे वा शृङ्गेरी विश्वविद्यालये तत्र निवसन्ति, परन्तु अस्माकम् आमन्त्रणं स्वीकृत्य यत्र कुत्रापि तिष्ठन्तु नाम कार्यक्रमस्य प्रारम्भे यथा कार्यक्रमस्य कोऽपि बाधः न स्यात् तदर्थं ते मङ्गलम् आचरन्ति इति हेतोः ते अपि धन्यवादार्हः। इति हेतोः अहं कार्यक्रमस्य प्रारम्भे व्यासश्री परिवारपक्षतः तेषामपि साधुवादं कृतज्ञतां सुस्वागतं च व्याहरामि। अत्र अस्माभिः सह ये सर्वे विद्वांसः विदुष्यश्च संयोजिताः सन्ति, बहवः मार्गदर्शकाः, बहवः आचार्याः, बहवः शोधछात्राः अस्माभिः सह संयोजिताः सन्ति। कार्यक्रमस्य प्रारम्भे समेषाम् आदौ तेषाम् अहं स्वागतं व्याहरामि। आदौ अत्र रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य विभागीय प्रमुखाः अतनु सन्ति, तेषामपि अहं स्वागतं व्याहरामि। अत्र डॉक्टर सुनेली देवी महोदया सन्ति, तत्र गगन चंद्र दे महोदयाः, गतिकृष्ण पाणिग्राही महोदयाः, पुनश्च नारायण नम्बोदरी महोदयाः जे केरलतः अस्माभिः सह संयोजिताः सन्ति, चक्रधर बेहरा महोदयाः जे पण्डिचेरी विश्वविद्यालयतः अस्माभिः सह संयोजिताः सन्ति, पुनश्च बहवः विद्वांसः अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदया अपि संयोजिताः सन्ति। समेषाम् आदौ अस्य कार्यक्रमस्य प्रारम्भे अहं समेषां स्वागतं करोमि। इदानीम् अस्माकम् आचार्याः भवन्तः जानन्ति कार्यव्यस्ताः सन्ति अस्माकम् आचार्याः सभापतयः। इदानीम् अहम् आचार्यान् अनुरुन्धे अस्य कार्यक्रमस्य उद्देश्यम् अस्माकं कृते तेषाम् आशीर्वचन पुरस्सरम् अस्य कार्यक्रम विषये तेषां प्रास्ताविकं भाषणं प्रस्तुवन्तु इति। आचार्यः। सर सर जॉइन तो अछंती देखा होजी किंतु सुनि पान नते सर अछंती। हां जॉइन करछन्ते देखा होची सर। हां श्रोतुं शक्यते। हां मां मां श्रोतुं शक्यते सर। एबे स्टडी करछो कृपया आशीर्वचनं प्रयच्छतु। अच्छा भवतु सर्वेभ्यः नमो नमः। प्रणाम। हां सर प्रणामः प्रणामः सुशान्त राज महोदयाः। भवन्तः अद्य अस्माकं सर्वेषां वरण्याः वराः भवन्ति, आधारपुरुषाः भवतु। सर्वेभ्यः नमो नमः। अस्माकं कार्यक्रमः प्रचलतु। अद्य तु नवरात्रि महोत्सवः। नवरात्रि महोत्सवम् उपलक्ष्य सर्वेभ्यः अहम् अभिनन्दनं शुभाभिनन्दनं स्वागतं सुस्वागतं विनिवेदयामि। महादेव्याः महामायाः आशीर्वादेन सर्वे सुस्थाः भवन्तु, निरामयाः भवन्तु, सुखिनः भवन्तु, कस्यापि दुःखं मास्तु। सम्प्रति मया व्यासश्री परिवार पक्षतः प्रार्थना कृता सरला देव्याः सविधे। सरला तु भवति अस्माकं विद्यादात्री, सा तु विद्या भवति, सा तु अस्माकं शक्ति स्वरूपिणी। एतत् ताते स्तुतारपुरुषाः सुशान्त राज महोदयाः ते विद्वांसः ते प्रतिभावन्तः भवन्ति। यं जा प्रतिभा सा एव शक्तिः। जां विहाय काव्यं न प्रसरेत् प्रसृतं वा उपहसनीयं भविष्यति। अतः पुनरेकवारं
भगवत्याः मातुः चरण पंकज तले प्रार्थना करोमि यत् तस्याः कृपया सर्वे वीर्यवन्तः शौर्यवन्तः शक्तिमन्तः भक्तिमन्तः भवन्तु। अद्य यः प्रमुखं पाण्डित्यम् अस्ति ते स्वकीय पाण्डित्येन अस्मान् सर्वान् आह्लादयन्ति। संस्कृत विभूषयन्तु सुशान्तराजस्तु महान् आलङ्कारिकः साहित्यिकः कविः तेषां योगदानेन व्यासश्री परिवारस्य गौरववृद्धिर्भवति। भवतु प्रशान्त महला महोदयाः सन्ति, बुद्धेश्वर महोदयाः सन्ति, अन्येपि बहवः अद्य योगयुक्ताः सन्ति। पुनरेकवारं नवरात्रेः अभिनन्दनं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। मातुः कृपा केवलम्। वयं धन्याः कृतकृत्याः आचार्याः भवताम् आशीर्वादेन। मातुः कृपा तु अस्माकम् उपरि वर्तते एव, भवतामपि आशीर्वादः अस्ति इति हेतुः अयं कार्यक्रमः विना विघ्नरहितः सन् प्रचलिष्यति इति हेतुः अस्माकं व्यासश्री परिवार पक्षतः भवतां कृते धन्यवादं कृतज्ञतां विनिवेदयामि। अस्तु, तर्हि इदानीं समयः सञ्जातः। अद्य ये अस्माकम् आधारपुरुषाः सन्ति ते भवन्ति साहित्यशास्त्रेषु कृतभूरि परिश्रमः, साहित्यशास्त्रेषु तलस्पर्शिनः विद्वांसः भवन्ति अस्माकं प्रोफेसर सुशान्त कुमार राज महोदयाः। इदानीम् आचार्याः अनुरुध्यन्ते ते तेषां विषयम् उपस्थापयन्तु इति। सर्वे समुत्सुकाः सन्ति भवतां भाषणं श्रोतुम् इति। आचार्याः। यस्येच्छया च कृपया मितया मदीये हृदकानने विकसितं नवचित् प्रसूनम् भक्त्या सदाखिल विदग्धवरस्य तस्य वन्दे प्रवृद्ध पुरुषस्य गुरो पदाब्जम् जयन्त्यजस्रं जगदम्बिकाम्बक द्वयीजया सर्वमिदं निरीक्ष्यते महाघभाजोऽपि कटाक्षितायया परं समृद्धिं नितरां वितन्वते जयन्तु ते श्रीगुरुपादरेणवो यदीय सामर्थ्य लभादपि प्रभु ध्यापकानां सरणिं समादरान् निषेवितुं चाहमनुस्नधीरपि नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्याः व्यासश्री परिवारस्य मुख्याः अद्यतन सभायां सभापतयः आधुनिक काव्य प्रजापतयः विविध विद्या विद्योतितान्तःकरणाः मम गुरवः आचार्याः शतपति महोदयाः तेषां चरणकमलतले नतिततिं विज्ञाप्य अग्रे सरति अयं जनः। समुपस्थिताः सन्ति अत्र अस्य कार्यक्रमस्य आयोजकाः समन्वयकाश्च अस्मज्ज्येष्ठाः आचार्य बुद्धेश्वर सरंगी महोदयाः येऽपि भवन्ति आशुकवयः साहित्यिकाश्च।
समुपस्थिताः सन्ति रायगंज विश्वविद्यालयस्य साहित्य विभागे विराजमानाः अस्मद् अनुजाः आचार्य प्रशांत कुमार महला महोदयाः अस्य कार्यक्रमस्य संयोजकाः समुपस्थिताः सन्ति मंगलाचरणकर्तारः वेदपुरुषाः दुर्गाशरण रथ महोदयाः अत्र समुपस्थिताः सन्ति अस्मत्पूज्याः आचार्याः चक्रधर मेहरा महोदयाः अस्मद्मित्राणि गगनचंद्र देव महोदयाः मित्रवराः नारायण लंबोदरी महोदयाः सुनेली देवी महोदयाः अपरे च सर्वे विद्वांसः काजल कुमार इति अवलोक्यते काजल कुमार महोदयाः अन्ये सर्वे गवेषकाः निदेशकाः गवेषण छात्राः अन्ये संस्कृत प्रेमिणः विद्वांसश्च अत्यंतं पवित्रोऽयं कार्यक्रमः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः आयोजितायां शत काव्य व्याख्यानमालायां अर्वाचीन काव्य गवेषणा धारा प्रसंगे प्रदत्त विषयोस्ति स्वामी श्रीमद् भगवत आचार्य प्रणीत काव्येषु गवेषणा धारा वास्तवतः अयं विषयः सर्वेषां कृते प्रायतः नूतन विषयः यतः प्रायतः सर्वे न जानन्ति यत् स्वामी श्रीमद् भगवत आचार्य कः तेन कविना कानि काव्यानि विरचितानि सन्ति तेन केवलं काव्यानि विरचितानि अथवा अन्यानि कानिचन पुस्तकानि विरचितानि सन्ति यतः गवेषकाः वयम् अस्माकं लक्ष्यं भवति ये जे आलंकारिकाः ये जे कवयः ये जे विद्वांसः साहित्य शास्त्रं संस्कृत वाङ्मयं रुद्धिमन्तं कृतवन्तः तेषु केचन परिचिताः सन्ति केचन प्रचार प्रसाराभावेन काल कबलिताः भवन्ति अयं श्रीमद् भगवत आचार्यः यद्यपि अत्यन्तं प्रसिद्ध आचार्यत्वेन ख्यातनामा आसीत् तथापि आधुनिका वयं तस्य विषये न तथा ज्ञानम् अस्माकं वर्तते वस्तुतः अद्य ये जे विद्वांसः वर्तन्ते गवेषकाः वर्तन्ते तेषां कृते समेषां कृते अत्यन्तम् उपादेयो विषयः अयं भगवत आचार्यः न आसीत् एकः कविः अयम् आसीत् एकः संस्कृत अनुष्ठानम्
एतस्य आचार्यस्य न केवलं काव्य निरूपण क्षमता वर्तते आसीत् अपितु काव्यानाम् अवलोकन क्षमता, समीक्षण क्षमता, न केवलं काव्य शास्त्रीय क्षमता दक्षता वा वेद शास्त्रादारभ्य यानि यानि शास्त्राणि वर्तन्ते तत्र सर्वत्र एव एतस्य अबाध गतिरासीत्। अतः एतस्य महात्मनः उपरि इदानीं चर्चां कर्तुम् अवसरः लब्धः। अतः सर्वेषां कृते धन्यवादान् विज्ञाप्य एतस्य विषये स्थलीपुराकन्यायेन अत्र समुपस्थापयिष्यामि। एकदा एतस्य आचार्यस्य विषये बुद्धेश्वर सरंगी महोदयाः वाणीविहार संस्कृत विभागे किंचित श्रुतवन्तः। अद्य समयः कियत् काल पर्यन्तं स्थास्यति इति न जाने, तथापि यावत् शक्यते अत्र किंचित सर्व विषयम् आधारीकृत्य किंचित उपस्थापयितुम् इह। वस्तुतः अयम् अत्र उपस्थापन विषयः भवति आधुनिक कविषु स्वामी भगवत आचार्यस्य परिचयः, वैदुष्यम्, अलौकिकत्वं च चर्चा इति प्रथम बिंदु। ततः परं तत् प्रणीत ग्रंथानां विवरणम्, ततः परं तत् प्रणीत काव्यानां परिचयः, ततः तत् प्रणीत काव्येषु गवेषणाधारा इति बिन्दवः अत्र सन्ति। ये इदानीं प्रायतः समस्या वर्तते गवेषकाणां कृते, यत् विषय चयन क्लेश आगच्छति, कथं कीदृशम् एव कीदृशः विषयः अस्माभिः अंगीकर्तव्य इति समस्या वर्तते सर्वत्र। अहं मन्ये जे साहित्यिकाः वर्तन्ते, जे वेदान्तिनः वर्तन्ते, जे वेद विद्या विशारदाः वर्तन्ते, जे दार्शनिकाः वर्तन्ते, तेषां कृते विषय चयन जनिता या समस्या वर्तते तासां समस्यानां समाधानमत्र अस्माभिः चिन्त्यते। सौहृदयाः, अपारे काव्य संसारे कविरेव प्रजापति, यतस्मै रोचते विश्वं तथेदं परिवर्त्यते इति आनन्दवर्धनाचार्यस्य यत् मतमस्ति। पुनश्च प्रतिभा विशेष नाम सरस्वती स्वादु तदर्थ वस्तु निस्यन्दमानां महतां कवीनां अलोक सामान्यमभिव्यनक्तिं परिस्फुरन्तं प्रतिभा विशेष। प्रतिभा विशेषस्य महत्वम् अस्माभिः ज्ञायते। अयमपि प्रतिभा विशेष श्रीमद् भगवत आचार्यस्य। प्रतिभा विशेषस्य चर्चायाः प्राक् अस्माकं मनसि जिज्ञासा वर्तते, कोऽयं भगवत आचार्यः इति। अयं स्वामी, अतः स्वामी भगवत आचार्यस्य परिचयः किंचित प्रदीयते अधुना। आधुनिक काव्य रचना परंपरायाम्, आधुनिक काव्य रचना परंपरा इति कथनेन के आधुनिकाः, अहं मन्ये, अहं वक्तुमत्र प्रभवामि यत् स्वातन्त्र्योत्तर काले ये जे कवयः काव्यानि विरच्य संस्कृत वाङ्मयं रुद्धिवन्तं कृतवन्तः, ते आधुनिक कवयः। ताः रचनाः आधुनिक रचनाः इति वक्तुं पारयामः। अयम् आचार्यः एतेन
यानि यानि काव्यानि विरचितानि सन्ति तानि सर्वाण्यपि स्वातंत्रोत्तरा काले एव रचितानि सन्ति। अतः आधुनिक काव्यम् इति वयं वक्तुं प्रारयामः। अतः आधुनिके काले जे जे कवयः सुनामधन्याः कवयः वर्तन्ते तेषु तेषु सुनामधन्य कविषु अयं वेदोपनिषद वेदांत भाष्यकारः प्रसिद्ध रामानंदी संप्रदायस्य परमाचार्यः शताधिक मौलिक ग्रंथानां प्रणेता मठाधीश्वरस्तथा परिव्राजक स्वामी श्रीमद् भगवदाचार्यः प्रमुखतरः महाकविरासीत् इत्यत्र नास्ति कापि विप्रतिपत्ति। साहित्य व्याकरण न्याय मीमांसा वेद वेदांत इत्यादि शास्त्रेषु अस्य महात्मनः अबाधगतिरासीत्। सर्वाण्यपि शास्त्राणि अधीत्य तत्रत्य सारान् च गृहीत्वा श्रीरामानन्द संप्रदायस्य अथवा श्री संप्रदायस्य मूलं तत्त्वं स्व समुद्घाटितवान् इति एतस्य प्रसिद्धिर्वर्तते रामानन्दी संप्रदायेषु। एतत् उक्तवन्तः अस्माकं पुरी स्थित बलराम कोट मठस्य मठाधीश्वरेण आचार्य डॉक्टर अयोध्यादास महाराज द्वारा एतत् प्रकाशितमासीत्। तत्तु बलराम कोट मठ रामानंदी संप्रदायस्य भवतु नाम। एतस्य पारिवारिक जीवनं किंचित् वदामः। असौ पंजाब देशस्य सियालकोट इति नगरे कन्याकुब्ज ब्राह्मण कुले जन्मं लेभे। अस्य पितुः नाम गंगादत्त त्रिपाठी माता च मारक्षी देवी इति। अस्य पितृदत्त नाम सर्वजित आसीत्। अस्य पूर्वजाः आंग्लजनैः प्रपीडिताः सन्तः उत्तर प्रदेशतः पंजाबं प्रति गतवन्तः। पिता पौरोहित्य कर्मणि स्वीय जीविकां निर्वहति स्म। सर्वजितः लालन पालन तो काशीनगरे स्थितेन स्वज्येष्ठ पित्रा पंडित श्री राम मौली त्रिपाठी शर्मणा एव संपादितम्। परन्तु तस्य प्राथमिक शिक्षा रावणपिरी नगरे देवेंद्र नामकस्य ज्येष्ठ भ्रातुः सहायेन संपन्ना। तदानीं सः ज्येष्ठ भ्रातुः पार्श्वे स्थित्वा हिंदी भाषां, उर्दू भाषां, संस्कृत भाषां च शिक्षितवान्। अतः सः स्वयमेव वदति मम हृदि संस्कृत भाषायाः बीजं ज्येष्ठ भ्रात्रेव निक्षिप्तम् इति तेन अंगीकृतं स्वकीये ग्रंथे। पुनश्च अयम् आचार्यः न केवलं तत्र संस्कृत भाषायाः निपुणः, अन्यासु भाषासु अपि धुरन्धर आसीत्। तस्य 14 वर्ष वयसि वैराग्यम् आगतम्। अतः आदौ स आर्य समाजी अभूत्। आर्य समाज पक्षतः सः समग्र भारतवर्षं गत्वा शास्त्रार्थमपि कृतवान्। ततः परं कियत्कालानन्तरं वैष्णव परिवारे तस्य प्रवेश अभूत्। समयक्रमे अयम् एव एतस्य आर्य समाजे यदा आसीत् एतस्य नाम भवदेव ब्रह्मचारी इति आसीत्। अयम् अयोध्यां गत्वा रामानंद संप्रदायस्य अनुगामिभिः सह जडितो अभूत्। अतः अनुप्राणितो अभूत्। ततः तत्र बड़स्थान महंत श्री राम मोहन हरदत्त महाराजेन वैष्णव संप्रदाय प्रति तत्र दीक्षा ग्रहणं कृतवान् इति। ततः सः रामानंदी संप्रदायस्य वैष्णवत्वेन
परिचितः आसीत् ततः परं तस्य नाम भगवत आचार्य इति संजातः। तस्य देश स न केवलं पंजाब मध्ये अयोध्या मध्ये अस्माकं पुरी मध्ये अपि आगत्य बहुकालं निवासं कृतवान्। अतः एतस्य अयं बहुभाषाभाषी आसीत्। प्रायतः 10 वा 12 भाषासु अयं वार्तालापं कर्तुं भाषणं कर्तुम् अपि समर्थः आसीत्। ओडिया भाषया बंगला भाषया अपि एतस्य दक्षता आसीत्। तया भाषया पुस्तकानि अपि सन्ति इति श्रूयते। तस्य कालोऽपि अत्र कालस्य विषये समस्या नास्ति। महात्मा गान्धिनः तत् भारत स्वाधीनता आन्दोलनम् आसीत्, तत्र अयमपि स्वाधीनता संग्रामे रूपेण अंशग्रहणं कृतवान्। अतः अयं महात्मा गान्धेः परम भक्तः आसीत्। अतः एतस्य कालगणनायाः अपि शंका नास्ति। अयम् 80-अधिक-18 ख्रीष्टाब्दे कार्तिक मासस्य कृष्ण गोपञ्चम्या तिथौ एव जन्मग्रहणम् अकरोत्। सः 20-अधिक-100 वर्षं यावत् जीवितम् आसीत् इति ज्ञायते। एतस्य वैदिष्यम् इदानीं चर्चायाः विषयः। अयं प्रथमकथा अयं बहुभाषा ज्ञानी आसीत्। बहुभाषा न केवलं संस्कृतम् अपितु मागधी, प्राकृत, फारसी, उर्दू, गुजराती, अंग्रेजी, हिंदी, ओडिया, बंगाली इत्यादि भाषासु अयं वार्तालापं करोति, भाषणं ददाति, तत्र वाग्युद्धमपि करोति, शास्त्रार्थमपि करोति इति अत्यन्तम् आशु कतिपय भाषासु अनेके ग्रन्थाः अपि समुपलभ्यन्ते। पुनश्च एतस्य वैदिष्यं वैदिक शास्त्रीय ज्ञानम् अयम् आसीत्। स कलिकतायाः खिदिरपुर महाविद्यालयात् वेदरत्नम् इति उपाधिं प्राप्तवान्। स बहुस्थानं गत्वा वेद निन्दुकैः सह शास्त्रार्थमपि अकरोत्। आनन्दमास्यस्य काल्पनिकत्वं खण्डनं कृत्वा स्व विद्वत्तायाः परिचयं दत्तवान्। वेदानाम् उपरि संस्कार भाष्य रचना अस्य वैदिक विद्वत्तायाः परिचयः आसीत्। वेदानाम् उपरि संस्कार भाष्यं, सामवेद भाष्यं, कृष्ण यजुर्वेद भाष्यम् इत्यादिकं तेन रचितम् इति अनन्तरं वदिष्यामः। तथैव एतस्य व्याकरण शास्त्रीय ज्ञानमपि अद्वितीयं वैयाकरणम् आसीत्। अयं पाणिनि व्याकरण शास्त्रस्य प्रसिद्ध विद्वान् आसीत्। आचार्य श्री राम नारायण गुरोः सिद्धांत कौमुदीम् अधीतवान्। स्वामी श्री सरोज दास महाराज समीपाद परम लघु मंजुषा महाभाष्यादीन् च अधीतवान्। सः नूतन शैल्या एव व्याकरण शास्त्रम् अध्यापयति इति प्रतिष्ठा वर्तते तस्य। पुनश्च अयं यतः वैष्णव आसीत्, अतः पाणिनि शैव तत्र पाणिनि व्याकरण विद्यमानानां कल्पित तत्त्वानां खण्डनम् अपि तेन सजुक्तियुक्तं कृतम् आसीत्। तत्र यथा पाणिनि शैव इति मतं तेन विखण्डितं। सः तस्य मते पाणिनि वैष्णव आसीदेव। जयादित्यस्य अष्टाध्यायी टीकागतस्य नृतावसाने नटराजराजम् इत्यादि आधारेण उपस्थापितं मतं तेन खण्डितं। तन्मते पाणिनिना माहेश्वर सूत्रावल्यां प्रथमे सूत्रे आदौ विष्णुपरकम् ओ वर्णस्य तथा लक्ष्मीपरकस्य ई वर्णस्य पाठः कृतः। तदनन्तरम् एव शिवपरकस्य उ वर्णस्य पाठः कृतः। अतः सः न कदापि शैव भवितुम् अर्हति, अपितु वैष्णव इति एतस्य मतम्। पुनश्च डम्बुर शब्दात् 14 सूत्राणि आगतानि इत्यपि तेन खण्डितम्। पाणिनेः पूर्ववर्तिभिः अवर्णादि वर्णमाला प्रस्तुता आसीत् इति तस्य जुक्तिरासीत्। अतः तन्मतेन पाणिनिना तत्तत्
न कृतं ततः पूर्वं कृतं अतः तत् पूर्वं कृतं तदेव अनुवर्तितम् अतः तत्र शिव डम्बुरुस्वरेण एव तत् गृहीतम् इति न युक्तियुक्तम् इति तेन प्रदर्शितम्। न केवलं व्याकरण शास्त्र न वा वैदिक ज्ञानम् अपितु दर्शन शास्त्र ज्ञानम् अपि तस्य अद्वितीयं दर्शन शास्त्र ज्ञानम् आसीत्। दर्शन शास्त्रे श्री हरदत्त द्विवेदी तस्य दर्शन शास्त्र गुरु आसीत्। तस्मादेव अयं न्याय दर्शनस्य वात्सायन भाष्यं, न्याय कुसुमांजलि, न्याय सिद्धांत मुक्तावली, सांख्य दर्शनम, योग दर्शनम, मीमांसा दर्शनम, वेदांत दर्शनम च आदितवान्। अतः अयं सर्वत्र अयं दार्शनिकत्वेनापि एतस्य ख्याति बहु आसीत्। अयं ज्योतिषशास्त्रीय ज्ञानमपि अस्य अद्वितीयं ज्योतिषशास्त्र ज्ञानमपि आसीत्। अयं स्वज्येष्ठ भ्रातुः समीपा ज्योतिषशास्त्रं पठितवान्। ज्योतिषशास्त्र सम्बलितं पुस्तकद्वयमपि तेन लिखितं। छन्दो ज्ञानं, छन्दशास्त्र ज्ञानमपि तस्य आसीत्। एतस्य भगवताचार्यस्य विविधासु रचनासु 30 अधिकानि छन्दांसि समुपलभ्यन्ते। अयं च आशुकवि आसीत्। तस्य भाषणं नितरां छन्दबद्ध संस्कृतमय भवति इति प्रतिष्ठा वर्तते। जे श्रुतवन्तः अयोध्यादास महाराज महोदयाः उक्तवन्तः ये ते यथा चिन्तयन्ति केवलं तेषां भाषणं छन्दबद्ध भाषणं भवति। तत्र न केवलम् अनुष्ठुप छन्दसा बृहद् छन्दसा अपि भाषणं कर्तुं ते समर्थाः भवन्ति इति तेषां विशिष्टं वैदुष्यम् आसीत्। पुनश्च साहित्यशास्त्रे ज्ञानं, साहित्यशास्त्रे तु अद्वितीय पाण्डित्यं वर्तते इत्यत्र शङ्का नास्ति। अस्य साहित्यशास्त्रीय गुरु श्री रामावतार शर्मा, श्री हरिदत्त द्विवेदी च इति प्रमुखौ आस्ताम्। काव्यशास्त्रानुसारिणी काव्यानि महाकाव्यानि च तस्य साहित्यशास्त्र ज्ञानस्य परिचायकानि सन्ति। पुनश्च अयं धर्मशास्त्रीय ज्ञानं, पौराणिक शास्त्रीय ज्ञानम् इत्यादि सर्वशास्त्र स्वतंत्र सर्वतंत्र स्वतंत्र इति यत् कथ्यते तस्य उदाहरण रूपेण अयम् आसीत् इत्यत्र नास्ति कोऽपि सन्देहः। एतत्तु शास्त्रीयं वैदुष्यम्। अपरापि वैदुष्यम् अपरमपि किमपि वैदुष्यं वर्तते। अपरापि विशिष्टा विद्वत्ता तस्य वर्तते। या विद्वत्ता न भूत न भविष्यति ततः पूर्वं नासीत्। यथा अयं श्रीमद्भगवदाचार्यस्य समीपे विद्यमाना विशिष्ट प्रतिभा नान्यत्र प्राप्यन्ते। यथा द्रुत लिखन शक्ति इत्युक्ते तत्र ये प्रत्यक्षदर्शिनः वदन्ति अयम् एककालं हस्तद्वयेन अपि लिखितं समर्थः भवति। पुनश्च एवं भवति एकस्मिन् पार्श्वे व्याकरणाचार्य किमपि वदति, अपर पार्श्वे साहित्य आचार्य किमपि वदति, तत्र हस्तद्वयभ्यामेव सः झटिति एव लिखति स्म इति एतादृशं वैशिष्ट्यं न कुत्रापि दृष्टं न कुत्रापि आगमिष्यति इति अद्वितीय वैशिष्ट्यं। पुनश्च प्रखर धीशक्तिरासीत् तस्य। अयं शतावधानी आसीत्। एककालं शतविदुषां प्रश्नानाम् उत्तरमपि दातुं समर्थः आसीत्। यत् शतावधानी अस्माभिः अष्टावधानी दृश्यते, शतावधानी दृश्यते, सोऽपि शतावधानी आसीत्। पुनश्च एतस्य सर्वधर्म समन्वय दक्षता, शास्त्रार्थ वेलायां सर्वधर्म समन्वय दक्षता आसीत्। पुनश्च शास्त्रार्थ निपुणता आसीत्। अयं स्वजीवन काल मध्ये 41 स्थलेषु गत्वा शास्त्रार्थान् कृत्वा दिग्विजय अभूत् इति प्रसिद्धि वर्तते। एतस्य वाग्मिता विश्वविख्याता आसीत्। स केवलं न केवलं भारतवर्षे अपितु इंडोनेशिया इत्यादि देशेषु अपि गत्वा संस्कृतेश्च भारतीय धर्म प्रचारं च कृतवान् इति प्रतिष्ठा वर्तते तस्य। अतः एतस्य महानुभवस्य स्वभाव अत्यन्तं विनय स्वभाव,
भक्ति भावना पूर्ण आसीत्, धर्म भावना पूर्ण आसीत्, सत्यनिष्ठता आसीत्, सदाचारिता आसीत्, सामाजिकता आसीत्, त्यागपरायणता आसीत्, निर्भीकता आसीत्, सांप्रदायिकता आसीत्, दृढता आसीत्, सरलता आसीत्, हसप्रियता आसीत्, परोपकारिता आसीत्, वात्सल्य भावना युक्ता आसीत्। अतः वैशिष्ट्य पूर्ण जीवन यापनं कृतवान् इत्यत्र नास्ति शंका। पुनश्च अनेन प्राप्ताः उपाधयः सम्मानानाय च बहुनि सम्मानानि बहु उपाधयः च एभि प्राप्ताः। तत्र यथा पंडितराज सम्मानम उपाधि, सारस्वत सार्वभौम उपाधि, महामहिमोपाध्याय उपाधि, सनातन धर्म सम्राट उपाधि, भाषा कविद उपाधि, शास्त्रार्थ कंठरव उपाधि, वेदरत्न उपाधि, निरुक्त भूषण उपाधि, व्याकरण शिरोमणि उपाधि, साहित्यालंकार उपाधि, तर्क पंचानन उपाधि, वेदांत केसरी उपाधि, विद्या भास्कर उपाधि, वैष्णव शिरोमणि उपाधि, सर्वतंत्र स्वतंत्र उपाधि, व्याख्यान वाचस्पति उपाधि, जति प्रवर उपाधि एवं श्री जगत गुरु श्री रामानंदाचार्य उपाधि च स प्राप्तवान्, उपाधिं च स प्राप्तवान्। एवं एतादृश विद्वत्तापूर्ण वैदुष्यपूर्ण जनस्य विषये अति स्वल्पसा समये किं वा वक्तुं पारयाम। तस्य इदानीं स्वामी भगवताचार्य प्रणीतानां ग्रन्थानां किञ्चित् विवरणम् अत्र उपस्थापयिष्यामः। साहित्य व्याकरण न्याय मीमांसा वेदांत उपनिषद धर्म शास्त्र पुराण इतिहास आदिषु कृत भूरि परिश्रमस्य श्री रामानंद स्वामी श्री भगवद आचार्यस्य विविधासु भाषासु परशत संख्यकाः प्रकाशित ग्रन्था समुपलभ्यन्ते। मम पार्श्वे प्रायतः 50 ग्रन्थाः वर्तन्ते इति तेषां विभाजनं निम्नक्त दिशा कर्तुं शक्यते। प्रथमं वैदिक ग्रन्थाः, ततः परं वैदिक ग्रन्थाः इत्युक्ते सामवेद संहितायाः संस्कार भाष्यं, शुक्ल यजुर्वेद संस्कार भाष्यम ईशादि दशोपनिषदां स्वतंत्र भाष्यानि तेन प्रणीतानि सन्ति। एवं वैदिक 16 संख्यकाः वैदिक ग्रन्थाः तेन प्रणीताः सन्ति। पुनश्च दर्शन ग्रन्था इत्युक्ते 8 दर्शन ग्रन्था। कथं न विशिष्टाद्वैत दर्शनम्, आनंद भाष्यानुवादः, वेदांत दर्शनस्य वैदिक भाष्यं, ब्रह्मसूत्रस्य वैदिक भाष्यं, श्रीमद् भगवद गीतायाः भगवद भाष्यम् इत्यादि 8 ग्रन्थाः तेन प्रणीताः। पौराणिक ग्रन्थाः अपि श्री रामेश्वर मीमांसा, दशरथ मोक्षः, वाल्मीकि संहिता, श्रीमद् भागवत विमर्श इत्यादि 9 पौराणिक ग्रन्थाः। वैष्णव ग्रन्थाः इत्युक्ते 27 वैष्णव ग्रन्थाः। भक्ति भागीरथी, आश्रम कंटकोद्धार, श्री संप्रदाय रक्षा, जति धर्म समुच्चय इत्यादि 27 ग्रन्थाः वैष्णव ग्रन्थाः ये भी प्रणीताः सन्ति। स्तोत्र ग्रन्थाः, तत्र ग्रन्थ नाम 24 स्तोत्र ग्रन्थाः ये भी प्रणीताः सन्ति। ततो पुनश्च 5 महाकाव्यानि अनेन प्रणीतानि सन्ति। तत्तु अनन्तरं वदिष्यामः। अपरे बालवाटिका मौलिक ग्रन्था, बालवाटिका लेखन मंजुषा, गुर्जर शब्दानुशासनम, रसस्योद्घाटन इत्यादि तत्र 12 मौलिक ग्रन्थाः अपि तैः रचिताः सन्ति। इदानीं स्वामी भगवदाचार्य प्रणीतानां काव्यानां किञ्चित् परिचयः अस्माभिः क्रियते। तेन 5 महाकाव्यानि, 24 स्तोत्र काव्यानि च विरचितानि सन्ति इति सूचना प्राप्यन्ते। तत्र महाकाव्यानि यथा श्री रामानंद दिग्विजय महाकाव्यम,
भारत पारिजात महाकाव्यम, पारिजात सौरभम महाकाव्यम, पारिजात उपहार महाकाव्यम, भारत भास्कर द्वय महाकाव्यम चेति पंच महाकाव्यानि तेन विरचितानि सन्ति। स्तोत्र काव्यानि अपि चतुर्विंशति स्तोत्र काव्यानि तेन विरचितानि सन्ति। श्री जतिराज स्तवराज, श्रीमद् जतीन्द्र विंशति, श्री जतिराज भंगम, सप्तशती, भक्ति कल्पद्रुम, प्रसन्न कल्पद्रुम, दिव्य दर्शनम, मातृस्तव, भगवत स्तुति, श्री भगवत स्तव, स्तुति कुसुमांजलि, श्री लोकोत्तरांबा चरणाश्रयम, भगवत स्तव मंजुषा एवं चतुर्विंशति स्तोत्र काव्यानि तेन विरचितानि सन्ति। अत्र गवेषणाधारायाः विषयः स्वामी भगवत आचार्य प्रणीतेषु काव्येषु गवेषणाधारा। वस्तुतः सहृदयाः एवि यानि यानि पुस्तकानि यानि यानि शास्त्राणि रचितानि सन्ति तानि शास्त्राणि आधारेण तत्तत् शास्त्रीय छात्राः गवेषणां कर्तुं समर्थाः भवन्ति। यथा साम वेदस्य संस्कार भाष्यम् इति आधारेण वैदिक छात्राः अपि वेद छात्राः अपि गवेषणा कार्यं कर्तुं समर्थाः भवन्ति। शुक्ल यजुर्वेद संस्कार भाष्यम् 10 उपनिषदामुपरि स्वतंत्र भाष्याणि तेन विरचितानि सन्ति। श्रीमद् भगवत गीतायाः उपरि भगवत भाष्यम्। अतः एतत् सर्वं यत् शास्त्रं यत् पुस्तकं वर्तते तत् पुस्तकम् आधारेण एकः शोध प्रस्तुतुं समर्थाः भवेम। अतः पुनश्च विशेषतः अस्माकम् अत्र चर्चायाः विषयो वर्तते यत् काव्यानां वा स्वामी भगवत आचार्य प्रणीत काव्येषु गवेषणाधारा। सहोदयाः एतेषां यानि यानि काव्यानि वर्तन्ते, यानि यानि महाकाव्यानि वर्तन्ते, तेषु महाकाव्येषु मम ज्ञानानुसारेण मम यथा ज्ञानं वर्तते तत्र रामानंद दिग्विजयस्य उपरि शोध कार्यं जातं। तत्र भारत पारिजात महाकाव्यस्य उपरि अपि शोध कार्यं मया कृतं। पुनश्च पारिजातोपहारः इत्यस्य उपरि शोध कार्यं न संजातं। पारिजातोपहारः पुनश्च पत्रवती पुनश्च अपरस्ति पारिजात सौरभम। पुनश्च अपरं महाकाव्यं वर्तते भारतस्य किमस्ति न भारत भास्करोदयः इति। एतस्य उपरि कार्यं कर्तुं शक्यते। पुनश्च न केवलं समीक्षात्मकम् अध्ययनम्, एतानि काव्यानि पश्यामः चेत् अत्र राजनैतिक प्रभाव, दार्शनिक प्रभाव, विविध शास्त्रीय प्रभाव वर्तते। अतः तत्तत् प्रभावं उदरीकृत्योऽपि भिन्नं भिन्नं कार्यं भवितुम् अर्हति। तत्र अहं तु अत्र स्थालीपुराक न्यायेन भारत पारिजात महाकाव्यस्य उपरि किञ्चित् वक्तुम् इच्छामि। तत्र अनेन महाकविना यानि पंच महाकाव्यानि विरचितानि सन्ति तेषु त्रीणि महाकाव्यानि नाम भारत पारिजात महाकाव्यं, पुनश्च पारिजात उपहार महाकाव्यं, पारिजात सौरभं चेति महाकाव्यत्रयम् महात्मा गान्धिनः महात्मा गान्धेः जीवन चरिताधारेण निर्मितमस्ति। अतः भारत पारिजात महाकाव्यं
तत्र श्रेष्ठमस्ति इति अहं विचिन्त्य तस्य उपरि किञ्चित् शोधकर्म मया कृतं तदेव अत्र उपस्थापयिष्यामि। तदा किञ्च सृष्टेः आरम्भतः भारतवर्षस्य वर्णनाम् आधारीकृत भारत भास्करोदय यत् पञ्चमं काव्यं वर्तते तस्य आभासोऽपि भारत पारिजात महाकाव्ये वर्तते। एतानि सर्वाणि महाकाव्यानि विशिष्ट रचना सम्बलितानि सन्तीति अनुभूयते। तेषु भारत पारिजात महाकाव्यं तत्र तत् महाकाव्यं सम्पूर्ण काव्य शास्त्रीय नियमाधारेण विरचितम् अस्ति इति मया समीक्षितम्। काव्यस्य नायक महात्मा गान्धी भगवतः श्रीकृष्णस्य अवतार रूपेण वर्णितः। यदा भारतवर्षे विघटनम् आगच्छति, समस्या आगच्छति, दुरवस्था आगच्छति, तदानीम् एव भगवान् स्व आत्मानं प्रकटीकरोति इति अतः यथा वर्तते श्रीमद्भगवद्गीतायां यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् धर्मस्य तदात्मानं सृजाम्यहम् इत्यादि। तथैवं यदा यदा येन अनेन उक्तं यदा यदा धर्म धियः पराहता तदा सदा तदा यत्र परात् पर प्रभु अवातरत् धर्म पथ व्यवस्थितिं विनिर्ममे नन्त तनु पुनः पुनः। अतः यथा तत्रैव भगवतः वचनानुसारेण सेव भगवान् श्रीकृष्ण साक्षादेव आगत्य अत्र एतस्य महात्मा गांधी रूपेण जन्म ग्रहणं कृतवान्। अतः कथमस्ति न विपत्तिरेष्ये निखिलेऽत्र लोके हाहेति शब्दे वितते जगत्सु मासे सहस्ये जगते कनाथ श्रीपुत्तली गर्भगृहं विवेश। पुत्तलीबाई गर्भं विवेश किमर्थं न यदा समाजे आंग्ल जनानां द्वारा अस्माकं भारतवर्षे हाहाकारमय अवस्था संजाता अभूत् तदानीम् एव स एव भगवान् श्रीकृष्ण महात्मा गांधी रूपेण पुत्तलीबाई गर्भे प्रवेशं कृतवान्। कथं कदा तदानीं कथं तत्र भारतवर्षस्य तत्र गौरवावस्था वर्णिता, भारतवर्षस्य दुरावस्था भी वर्णिता वर्तते। भारतवर्षस्य गौरवावस्था कथं न पुरा समस्तं जगदध्यभासयत् प्रदानतो ज्ञान महामणेरलम् अशिक्षयत् जीवन पर्व सर्वरि विभेदनम यत् प्रथमे ऋणे काले भारतवर्षस्य सृष्टिरासीत् इति समाततं मो महातमश्चयं निरद्धुमज्ञान कला विवर्जितः वसुंधरायां श्रुतिभास्कर प्रभा प्रकाशयामास च जत्र स प्रभु। श्रुतिभास्कर प्रभा एव जगतः सृष्टे प्रारंभतः एव आविर्भूत अभूत्। अतः अस्माकं भारतवर्षस्य गौरवावस्था यथा आसीत् ये आंग्ल कवलेन कवलिता अस्माकं भारतस्य अवस्था तत्र अभी वर्णनं कृतवान्। यदा केचित् निराहार परायणा वा केचित् सदा अर्धोदर भोजना वा केचित् द्वितीयन्नि तथा च केचित् तार्तीय के भुञ्जत दुःख दुःखान्। कः अनुदर कः एकं दिनं न खादितवान्, कः दिनद्वयं, कः तृतीय दिनं, कः वा चतुर्थं दिनं पर्यन्तम् उपवासं यदा स्थास्यन्ति तदैव यदा येन प्रकारेण मनुष्य जातिर् दुस्था तथा सन् पशवोऽपि नूनं नग्ना कथं कारमिमे सहन्तां हैमन्तिका तीव्र सरासनाथा। देखो पश्यन्तु एतादृशी अवस्था अस्माकं भारतवर्षस्य यदा आसीत् तदानीमेव अयं
महात्मा गांधी जन्म ग्रहणं कृतवान् इति तेन प्रकाशित दया भयाचार विचार शिक्षणान् महात्मा गांधी सकल श्रुति श्रुत अलौकिको यः सुख शांति धारक सता मुखोच्चारित राम नामक इत्यादि बहु जयन्त्यसौ कोपि महा जमीश्वर पवित्र स्त्री निजगति जमजसा इत्यादि बहु वर्णना तेन कृता वर्तते। अतः तत्र महात्मा गांधी अस्य काव्यस्य नायक रूपेण तत्र वर्णितो वर्तते। अयं महात्मा गांधी न केवलं मानव रूपेण स्वयं श्रीकृष्णस्य अवतार एव आसीत् इति अत्र महाकाव्ये तत्र काव्य लक्षण गतानां सर्वेषामपि यत् नियमाः वर्तन्ते तत् सर्वेषामपि अत्र संयोजितं वर्तते। अत्र पुनः एक विषयः अत्र अयं महात्मा वीर रूपेण अत्र वर्णितो वर्तते। सर्वे वयं जानीमहे यत् वीररसः इति युद्धवीरः धर्मवीरः दानवीरः दयावीरश्चेति अस्माकं महाकाव्यस्य लक्षणानुसारेण तानाम् एकंगी रस इष्यते। शृंगारो भवतु वीरो भवतु शान्तरसो वा भवतु एकरस अंगिरसत्वेन निवेशनीयः इति नियमः वर्तते। तन्नियमाधारेण अस्मिन् महाकाव्ये अपि भगवत् आचार्येण वीररसः मुख्य रसरूपेण अथवा अंगिरसरूपेण संयोजितः स च वीरः युद्धवीर रूपेण वर्णितो वर्तते। अत्र समस्या आसीत् अयं युद्धवीर अयं महात्मा गांधी युद्धवीरो धर्मवीरो दानवीरो दयावीरो वा दयावीरत्वमपि संगच्छते दानवीरत्वमपि संगच्छते धर्मवीरत्वमपि संगच्छते। अयं तु आंग्लजनैः सह युद्धम् अकरोत् अतः युद्धवीरत्वमपि संगच्छते। अत्र नूतन गवेषणम् अस्माभिः कृतं। वस्तुतः वीर इति रूपे इति कथनेन तत्र न तु दानवीरे न वा दयावीरे न वा धर्मवीरे एव अर्थ संगच्छते अपितु युद्धवीरे एव रूढिरागच्छति। अतः अयं युद्धवीर पुनः युद्धवीर कथमस्ति अयं तु सर्वदा दानप्रदः आसीत् अयं तु धर्मप्रदः आसीत् धर्मपरः आसीत् दानपरः आसीत् दयापरः आसीत् एतस्य युद्धं तु न कृतवान्। अतः अत्र अस्माभिः गवेषणा कृता यत् युद्धम् अस्त्रेण भवति युद्धम् अस्त्रेण भवति तत्तु अस्त्रं द्विधा विभज्यते एकं हिंसास्त्रं द्वितीयम् अहिंसास्त्रं। हिंसास्त्रस्य प्रसिद्धि प्रतिष्ठा समग्र विश्वे वर्तते परन्तु हिंसा अहिंसा अस्त्रस्य प्रसिद्धि महात्मा गान्धिना एव कृता। अतः अहिंसा अस्त्र बलेन हिंसास्त्रस्यापि पराजय कथं भवति इति महात्मा गान्धिना कथं कृतम् इति अत्र प्रतिपादितं वर्तते। अतः नूतन गवेषणाधारा अत्र अस्माभिः समुपस्थाप्यते इति अहं वक्तुं शक्नोमि। तथैव अत्र शृङ्गारादि रसाः अपि वर्तन्ते करुणरसः वर्तते रौद्ररसः वर्तते भयानकः विभत्सः अपि रसः वर्तन्ते भावध्वनि अपि अत्र प्रमुख रूपेण वर्तते। प्रमुख नाम अत्र अंग प्रमुख अंगत्वेन वर्तते। तत्र भावध्वनिः अपि तत्र उदाहरणम् अत्र प्रदत्तमस्ति वीरध्वनिः अपि उदाहरणं प्रदत्तमस्ति। यद्वा भवतु अत्र गुणानाम् अपि प्रयोग तत्तद् औचित्याधारेण तत्र गुणानाम् अपि प्रयोगः वर्तते। अलङ्काराः अपि रसानुकूलाः अलङ्काराः वर्तन्ते ध्वनयः वर्तन्ते। अतः काव्य शास्त्रीय नियमानुसारेण एतत् महाकाव्यं निरूपितम् अस्ति इति अत्यन्तम् उत्कर्षस्य प्रकर्षस्य विषयः। पुनश्च एतस्य निर्मितानि अपराणि यानि काव्यानि वर्तन्ते श्री रामानंद दिग्विजय महाकाव्यं तत्र रामानन्दस्य
आचार्य रामानंद तत्र विशिष्टाद्वैत दर्शन रामानंदी संप्रदाय रामानुज संप्रदायश्च वर्तते। तत्र रामानंद संप्रदायस्य यः प्रवर्तकः आचार्य रामानंद, तस्य रामानन्दस्य जीवनचरितम् आधारीकृत्य एतस्य महाकाव्यस्य रचना कृता। अतः एतस्यापि वैशिष्ट्यम् अत्यन्तं वर्तते। समय अभावात् तस्य उपरि चर्चा न क्रियते। इतः परं भारत तत्र भारत भास्करोदय इति यत् महाकाव्यं वर्तते, तत्र भारतस्य अत्यन्तं तत्र वेद समाज वैदिक समाजादारभ्य इदानीन्तन समाजं पर्यन्तं भारतस्य अवस्था विषये वर्णना वर्तते। अत्यन्तं महत्वपूर्णं काव्यं वर्तते। अतः एतेषां काव्यानाम् उपरि गवेषणाधारा प्रसरिता भवेत्। न केवलम् एतानि महाकाव्यानि, अन्यानि अपि काव्यानि वर्तन्ते, स्तोत्र काव्यानि अपि वर्तन्ते। एतेषां काव्यानाम् उपरि बहु गवेषणाः भवितुम् अर्हति। अतः न अधिकं वदामि। मां श्रुतवन्तः, समयं दत्तवन्तः, अतः सर्वेषां कृते कार्तज्ञं विनिवेद्य मम गुरव शतपथि महोदयानां चरणकमलयोत्तरे नतिततिं विज्ञाप्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवाद। धन्यवादाः आचार्याः। भवन्तः सुष्ठु प्रतिपादितम् अस्माकं विषयस्य यद् लक्ष्यं वर्तते तत्र गवेषणाधारा, तस्मिन् विषये भवन्तः सम्यक् रूपेण आलोचितवन्तः। अयं विषयस्तु अस्माकं समेषां कृते नूतनः वर्तते। अस्माकं लक्ष्यं भवति छात्राणां समक्षे वा छात्राणां समीपे नूतनं विषयम् आनीय तत्र छात्राः कथं नूतनेषु विषयेषु आग्रहिणः भवन्तु, एतत् अस्माकं लक्ष्यं वर्तते। तस्मिन् प्रसंगे भवन्तः सम्यक् रूपेण उपस्थापितवन्तः। स्वामी भगवताचार्य आचार्यः कः आसीत्, कानि तस्य काव्यानि, कति काव्यानि रचितानि, अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। न केवलम् अयं कविः परन्तु एकं संस्कृतानुष्ठानं भवन्तः उक्तवन्तः। अस्मिन् प्रसंगे तेषां परिचयः, वैदुष्यम्, अलौकिकं पाण्डित्यम् अस्मिन् विषये भवन्तः आलोचितवन्तः। पुनश्च प्रणीतानां ग्रन्थविवरणं, काव्यपरिचय विषये भवन्तः सम्यक् उक्तवन्तः। तेषां काव्यानाम् उपरि कथं गवेषणा भवितुमर्हति, कथं छात्राः गवेषणं कर्तुं प्रभवेयुः, अस्मिन् विषये अपि भवन्तः उक्तवन्तः। तत्र आधुनिक कविषु इमे आगच्छन्ति। आधुनिक कवीनां संज्ञा निर्धारणं भवन्तः कृतवन्तः। स्वाधीनोत्तर काले ये कविताः रचयन्ति ते भवन्ति इदानीम् आधुनिक कवयः भवन्ति। रामानन्दी संप्रदायस्य मूलं तत्त्वम् इमे उद्घाटितवन्तः। पंजाब प्रदेशे येषां जन्म, तेषां विषये भवन्तः सम्यक् रूपेण उपस्थापितवन्तः। खिदिरपुर महाविद्यालयतः वेदरत्नम् उपाधिम् इमे लब्धवन्तः। पुनश्च पाणिनिः, वयं सर्वे जानीमः, पाणिनिः भवति शैव संप्रदायेषु अन्तर्गतः, परन्तु इमे आचार्याः पाणिनि न शैवः आसीत्। एतत् विषये इमे सप्रमाणम् उपस्थापितवन्तः। वैष्णवः, पाणिनिस्तु वैष्णव संप्रदाय अंतर्भुक्तः आसीत्, येषाम् अभिमतम् आसीत्। तत्र दर्शनशास्त्रे इमे महान्तः विद्वांसः, न केवलं दर्शनशास्त्रे, तत्र ज्योतिषशास्त्रे, छन्दशास्त्रे अपि साहित्येषु येषां महती अबाधा गतिः अपि वर्तते। बहुषु सम्मानेषु इमे भूषिताः आसन्। येषां ग्रन्थ विषये यथा भवन्तः उक्तवन्तः, तत्र वैदिक ग्रन्थाः, तत्र 16 वैदिक ग्रन्थाः सन्ति। तेषु सामवेद संहिता, संस्कार भाष्यादि बहवः ग्रन्थाः सन्ति। दार्शनिक ग्रन्थाः अपि 8 ग्रन्थाः सन्ति। पौराणिक ग्रन्थाः बहवः सन्ति।
तत्र वैष्णव सप्तविंशति वैष्णव ग्रन्थाः पुनश्च चतुर्विंशति स्तोत्र ग्रन्थाः पंच महाकाव्यानि पुनश्च द्वादश मौलिक काव्यानि एतेषां कृतिषु वर्तते यथा भवन्तः उक्तवन्तः तत्र महाकाव्यानि येषु महाकाव्येषु छात्राः गवेषणं कर्तुं प्रभवैः तेषु रामानन्द दिग्विजय महाकाव्यं यस्मिन् विषये भवन्तः अपि गवेषणं कृतवन्तः इति भवन्तः सूचितवन्तः तत्र पुनश्च तत्र प्रति तस्योपरि संप्रदाय रामानंद दिग्विजय महाकाव्यस्योपरि अत्र धीरेन राय नामकस्य कश्चन कृतवान् अहं तु भारत पारिजात महाकाव्यस्योपरि गवेषणां कृतवान्। अस्तु अस्तु तर्हि तत्र सर्वे छात्राः जे खलु छात्राः वेदं नीत्वा अध्ययनं कुर्वन्ति ते वैदिकग्रन्थानाम् उपरि जे सर्वे छात्राः दर्शनं नीत्वा अध्ययनं कुर्वन्ति ते तेषां दार्शनिकग्रन्थानाम् उपरि गवेषणं कर्तुं प्रभवैः पुनश्च येषां काव्येषु भारतपारिजातं तत्र पारिजातोपहार महाकाव्यं पुनश्च पारिजात सौरभं भारत भास्करोदय एतानि महाकाव्यानि एतेषां सन्ति तत्र भारत पारिजातं पारिजातोपहार महाकाव्यं पारिजात सौरभं अत्र आलोच्य विषयः अत्र मुख्य नायकत्वेन अत्र महात्मा गान्धी तत्र वर्णितो अस्ति। महात्मा गान्धी भवति महान् वीरः तत्र कीदृशः वीरः तत्र धर्मवीरः दयावीरः दानवीरः एवं प्रकारेण तत्र वीराणां परिकल्पनम् अस्मिन् काव्ये दृश्यते तत्र राजनैतिक प्रभावः अपि वर्तते दार्शनिक प्रभावः अपि वर्तते एतेषां महाकाव्येषु अलङ्कारोक्तानि सर्वाणि लक्षणानि संगतानि भवन्ति इति भवन्तः उक्तवन्तः यद्यपि बहु आलोच्य विषयः वर्तते यतोहि अस्माकं समयः स्वल्पः तत्र भवन्तः स्वल्पीयसा कालेन सारगर्भकं गवेषणापूर्णं तथ्यपूर्णं तत्त्वसम्बलितं भाषणम् अत्र भवन्तः उपस्थापितवन्तः मन्ये अस्माकं छात्राणां महान् उपकारः भविष्यति इति हेतु व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतञ्जलिं व्याहरामि भवतां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अस्माकं व्यासश्री परिवार पक्षतः आयोजितेस्मिन् कार्यक्रमे न केवलम् अस्माकं छात्राः न केवलम् उत्कलप्रदेशतः तत्र भारतात् कोणानुकोणतः विद्वांसः मार्गदर्शकाः गवेषकाः अत्र संयोजिताः सन्ति। अस्माभिः सह संयोजिताः आसन् कुलदीप कुमार महोदय दिल्लीतः तत्र झारखण्डतः संयोजिताः सन्ति गतिकृष्ण पाणिग्राही महोदयाः केरलतः संयोजिताः सन्ति नारायणन् नम्बोदरी महोदयाः अस्माकं मनोरञ्जन दास महोदयाः मुंगबड़िया महाविद्यालयस्य संस्कृत विभागस्य अध्यक्षाः सन्ति पुनश्च अस्माभिः सह संयोजिताः सन्ति मातृकल्पाः सावित्री सत्पथी महोदयाः पुनश्च तत्र आसामतः रुणिमा शर्मा अस्माभिः सह संयोजिताः आसन् पण्डिचेरीतः चक्रधर बेहरा महोदयाः संयोजिताः आसन् अपि च अत्र बहवः शोधछात्रा अस्माकं विश्वविद्यालय पक्षतः संयोजिताः सन्ति। अत्र ये सर्वे संयोजिताः सन्ति तेषां समेषां कृते साधुवादं कृतज्ञतां विनिवेदयामि धन्यवादं च अर्पयामि व्यासश्री परिवार पक्षतः यतोहि अस्माकं छात्राः भवन्ति अस्माकं कृते सम्पत् यदि छात्राः न भविष्यन्ति तर्हि अस्माकं कार्यक्रमः तर्हि कः वा के वा श्रोष्यन्ति इति हेतुः समेषां कृते सर्वेषां छात्राणां कृते आदौ अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। अपि च आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति अस्मिन् विषये सूचनां दातुम् अहम् अनुरुन्धे अस्माकम् आचार्यान् षडङ्गी महोदयान्। धन्यवादः प्रशान्तकुमार महोदयः बहु शोभनं व्याख्यानं जातं सुशान्तराज महोदयास्तु तलस्पर्शेण विद्वांसः भगवदाचार्य रचित काव्यानाम् उपरि सम्यक् दिग्दर्शनं तैः प्रदत्तम्। इदानीं ये छात्राः सन्ति तदाधारेण स्वकीयं गवेषणं कुर्वन्तु। आगामिनि भानुवासरे प्रायशः वानकी महाकाव्यस्य उपरि गवेषणाधारा इति विषयः सोमनाथ महोदयेन उपस्थापयिष्यते। इदानीं समयः सञ्जातः अतः
अहम् अनुरुन्धे अस्माकं उमाकान्त पण्डा महोदयः शान्तिमन्त्रम् उपस्थापयन्तु। सुसन्तराज महोदयाय पुनः पुनः धन्यवादान् व्याहरन्ति। हरिः ओम श्री गुरुभ्यो नमः। वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसा पुरस्तात् तुमेकविदित्वा मृत्युमाङ्मीति नान्या पन्था विद्यते अयनाय सोऽस्ति प्रजाभ्यो परिपालयन्तं न्यायेन मार्गे न महिषा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। नमो नमः। नमो इदानीं नमः। सर्वे उद्घाटयन्तु। विश्वकल्याणार्थं वयं तावत् प्रार्थनां करिष्यामः। सर्वे भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं भवेत्। ॐ शान्तिः शान्तिः। हरि ओम। नमो सर्वे नमो नमः।